तारानायकशेखराय जगदाधाराय धाराधरच्छायाधारककन्धराय गिरिजासङ्गैकशृङ्गारिणे नद्याशेखरिणे दृशातिलकिने नारायणे नास्त्रिणे नागैः कङ्कणिने नगेन गृहिणे नाथाय तुभ्यं नमः। सर्वेभ्यो नमः। अद्य भासकृतस्य प्रतिमानाटकस्य प्रस्तावं कर्तुम् इच्छामः। रामायणस्य कथाम् आश्रित्य इदं नाटकं भासेन रचितं, किन्तु मुख्यतया अत्र द्रष्टव्यः अंशः कः इति चेत् मूलरामायणे या कथा दृश्यते तस्याः किञ्चित् परिवर्तनं क्रियते अनेन नाटककारेण। वयं सर्वे जानीमः, अयोध्याकाण्डे श्रीरामस्य पट्टाभिषेकः इष्टः भवति दशरथस्य इति। तत्र अत्रैव कथायाः अत्र आरम्भः। बालकाण्डस्य कथा अत्र नास्ति, अयोध्याकाण्डकथा एव अत्र आरभ्यते। एकः मुख्यः विषयः कः इति चेत् श्रीमद्रामायणे तादृशसन्दर्भे भरतशत्रुघ्नौ अयोध्यायां न भवतः इति। तत्र एतौ द्वौ अपि मातुलकुलं युधाजित् नगरम् एतौ प्रेषितौ। गच्छता मातुलकुलं भरतेन तदानघः शत्रुघ्नो नित्यशत्रुघ्नो नीतः प्रीतिपुरस्कृतः इति। भरतेन साकं शत्रुघ्नः अपि केकयदेशं नीतः इति विचारः तत्र वर्तते। प्रतिमानाटकानुसारेण तु केवलं भरतः तत्र गतः इति वर्तते। भरतः एकाकी तत्र गतः। दशरथस्य मरणादनन्तरमपि एकाकी भरतः अयोध्यां प्रति आगच्छति इति कश्चन व्यत्यासः कृतः, तत् मनसि निधेयम्। अपि च अन्यः कः विषयः इति चेत् दशरथेन स्वोद्देशं भरतशत्रुघ्नौ तत्र दूरदेशं प्रेषितौ इति। दशरथस्य मनसि का आशा वर्तते? रामस्य अभिषेकः कर्तव्यः, रामः मम उत्तराधिकारी भवतु इति। किन्तु तस्य मनसि शङ्का वर्तते। भरतः यदि वर्तते तर्हि रामाभिषेकस्य विघ्नो भवति इति दशरथस्य मनसि वर्तते। तत्र रामायणे यदा सः अभिषेकं कर्तुम् इच्छति तदा रामं प्रति दशरथः वदति एवं, विप्रोषितश्च भरतो यावदेव
पुरादितः तावदेव अभिषेकस्ते प्राप्तकालो मनो मम। यदा भरतः प्रोषितः प्रवासे स्थितः तदानीमेव तव अभिषेकः युक्तः इति अहं चिन्तयामि। किं तर्हि भरतस्य स्वभावः कः? किं भरतः विघ्नं करोति इति चेत् वदति भरतः उत्तमः मनुष्यः, अपि च ज्येष्ठानुवर्तनम् अभ्युपगच्छति, ज्येष्ठ एव राजा भवतु इति अभ्युपगच्छति। तथापि यदि तस्य मनः राज्याय स्पृहयालु भवेत् तदा किं कर्तव्यम्? अतः यदा भरतो अत्र नास्ति तदानीमेव अभिषेकः कर्तव्यः। कामं खलु सतां वृत्ते भ्राता ते भरतस्थितः, ज्येष्ठानुवर्ती धर्मात्मा सानुक्रोशो जितेन्द्रियः, किन्तु चित्तं मनुष्याणाम् अनित्यमिति मे मतिः। सताञ्च धर्मनित्यानां कृतशोभि च राघव इति इत्युक्त्वा उद्देश्यपूर्वकमेव भरतस्य अनुपस्थितौ रामाभिषेकं कर्तुमिच्छति दशरथः। तत् श्रुत्वा रामः अपि तद्विषये मौनं धारयति। रामेण वक्तव्यमासीत् भरतः अत्र आगच्छतु, भरतस्य उपस्थितावेव अभिषेकप्रयत्नः भवतु इति, किन्तु रामेणापि तथा नोक्तम्। अतः अभिषेकस्य प्रयत्नः जातः। अपि च रामाभिषेकस्य विघ्नरूपेण कैकेय्याः वरद्वयम्। तादृशवरद्वयं कथं प्राप्तम् इति चेत् कैकेयी स्वयं वदति, पुरा देवासुरे युद्धे पित्रा ते मम राघव रक्षितेन वरौ दत्तौ सशल्येन महारणे। तत्र महारणे देवासुरयोर्युद्धे दशरथः अपि देवानां पक्षं स्वीकृत्य युध्यते स्म। तदा सशल्यः एकं शल्यम्, एकः बाणः तादृशं किञ्चित् आयुधं तस्य शरीरे प्रविष्टं। तदा तस्य प्राणानामेव अपायः आसीत्, शत्रवः तं निघ्नन्ति इति स्थितिः आसीत्। तदा कैकेयी दशरथं ररक्ष। अतः तेन वरद्वयं दत्तम्। तत्र मे याचितो राजा भरतस्याभिषेचनं गमनं दण्डकारण्ये तव चाद्यैव राघव इति वदति। प्रथमं दशरथाय उक्त्वा सः निस्संज्ञः तत्र स्थितः, स्वयं रामाय किमपि वक्तुं न शक्तः। तदा कैकेयी स्वयमाह एव इति एतादृशकारणेन प्राप्तयोः द्वयोः वरयोः आश्रयेण भरताय राज्यं दीयते इति कथा रामायणे वर्तते। किन्तु प्रतिमानाटके, भासस्य प्रतिमानाटके कारणम् अन्यथा कथ्यते। कैकेय्याः विवाहस्य काले तस्याः पिता दशरथम् एवं प्रययाचे, यदि कैकेय्याः पुत्रः उत्तरत्र राजा भविष्यति तदानीम् एव अहं कैकेयीं, मम सुतां कैकेयीं तुभ्यं दास्यामि, नान्यथा इति। एवञ्च विवाहशुल्करूपेण
अनेन स्वराज्यं कैकेय्याः पुत्राय दत्तम्। अतः कैकेयी इदानीं याचते। पूर्वमेव आवयोः विवाहस्य काले तया प्रतिज्ञातमासीत् मम पुत्रः राज्यं लप्स्यते इति। इदानीं तु गूढतया त्वं कौसल्यायाः पुत्राय रामाय राज्यं दातुमिच्छसि, एतत् न न्याय्यं, मम पुत्राय राज्यं दातव्यम्। पूर्वं तथा वचनं दत्तं खलु, अतः कारणात् दशरथेन भरताय एव राज्यं दातव्यमासीत् इति प्रतिमानाटकानुसारेण। अत्र वरद्वयं युद्धकाले दत्तम् इति अत्र नोच्यते, अपि तु शुल्ककारणात् इति उच्यते। अयं व्यत्यासः दृश्यते। तादृश रामगमनकारणत्वेन कैकेय्या कृतायाः प्रार्थनायाः मूलबीजं विवाहकाले कृतः प्रतिज्ञाविशेषः इति। अयम् एकः व्यत्यासः, इदमेकम् अन्तरम्। अपि च अन्यत् किमिति चेत्, यदा सीतारामलक्ष्मणैः वनं प्रति गन्तव्यं, तदा कैकेयी स्वयं वल्कलानि तेभ्यः अदात् इति रामायणे वर्तते। रामायणे कथा तथा वर्तते। त्वया अद्यैव गन्तव्यं वनं प्रति, चीरवल्कलधारिणा त्वया गन्तव्यम्, अतः वल्कलानि दास्यामि, धारय इति त्रिभ्यः अपि कैकेयी एव वल्कलानि ददौ इति रामायणे। अथ चीराणि कैकेयी स्वयमाहृत्य राघवम् उवाच परिधत्स्वेति जनौघे निरपत्रपा। अपत्रपा नाम लज्जा, निरपत्रपा निर्लज्जा। सर्वेषां जनानां पुरस्तादेव सा ददाति लज्जां विना इति मूलरामायणे वर्तते। किन्तु प्रतिमानाटके केवलं परिहासार्थं प्रथमं सीता वल्कलानि धारयति, ततः रामः तत्र आगच्छति, सर्वः विषयः ज्ञायते, वनाय गन्तव्यमिति। तदा एका तापसी तानि वल्कलानि ददाति। रामलक्ष्मणसीता त्रयः अपि तादृशानि वल्कलानि धारयन्ति इति प्रतिमानाटके वर्तते। इदमपि एकम् अन्तरम्। अन्यः कः विशेषः अत्र दृश्यते इति चेत्, रामः वनं गतः, भरतः रामं प्रत्यावर्तयितुं गच्छति। तादृशगमनवेलायां दूरतः भरतं दृष्ट्वा रामः तस्य स्वागताय प्रथमं लक्ष्मणं प्रेषयितुम् इच्छति। ततः सीता एव गच्छतु, सीता गत्वा भरतम् आनयतु इति भासेन कथा कल्पिता प्रतिमानाटके। मूलरामायणे तु रामः लक्ष्मणः सीता च उटजे कुटीरे उपविष्टाः, त्रयोपि उपविष्टाः। तदा तत्र भरतः स्वयम् आगतः, तान् ददर्श इति मूलरामायणे वर्तते। निरीक्ष्य समुहूर्तं तु ददर्श भरतो गुरुम् उटजे
राममासीनं जटामण्डलधारिणम् उपविष्टं महाबाहुं ब्रह्माणमिव शाश्वतं स्तण्डिले दर्भसंस्तीर्णे सीतया लक्ष्मणेन च मन्निर्मितमिदं दुःखं प्राप्तो रामः सुखोचितः धिक् जीवितं नृशंसस्य मम लोकविगर्हितम् इत्येवं विलपन् दीनः प्रस्विन्नमुखपङ्कजः पादावप्राप्य रामस्य पपात भरतो भुवि तथा पपात रामस्य पादौ स्पृष्टुं न अशक्नोदिति दूरादेव पपात तस्मात् पादावपि स्पृष्टुं न शक्तः इति मूलरामायणे वर्तते। तत्र प्रतिमानाटके तु रामः सीतां तत्र प्रेषयति, सीता एव भरतं पर्णशालां प्रति आनयति इति कथा वर्तते। एवं बहुत्र कथायाम् अन्तराणि दृश्यन्ते। नाटककारेण एवं मूलकथायाः परिवर्तनं युज्यते वा न वा इति अन्यः विषयः। तत्र रसानुगुण्येन कथायां परिवर्तनं कर्तुम् अर्हन्ति कवयः इति आनन्दवर्धनादयः वदन्ति। एवमेव कालिदासेपि वयं पश्यामः अभिज्ञानशाकुन्तले तत्र दुर्वासशापस्य कथा मूलमहाभारते नास्ति, शापप्रसङ्ग एव तत्र नास्ति। केवलं दुष्यन्तः दौष्ट्येन जानन्नपि इयं शकुन्तला मया सह तपोवने आसीत्, तया साकं मम सम्पर्कः जातः इत्यादिकं सर्वं जानन्नपि अहं त्वां न जानामि इत्येव वदति। जनाः किं चिन्तयेयुः, एवं वयं तपोवनं गत्वा एवं कृतवान् इति जनैः ज्ञायते चेत् मम कीर्तेः का कथा इति चिन्तयित्वा शाठ्येन सः तां निराकरोति इति मूलमहाभारतकथायां वर्तते। किन्तु कालिदासेन तत्र दुर्वाससः शापात् विस्मरणं जातम्, अतः सः तां निराकरोति इति कथा परिवर्तिता। एवम् अपि च मूलमहाभारते कथं वर्तते इति चेत् शकुन्तला पुत्रेण साकम् आगच्छति, पुत्रः तस्याः जातः, पुत्रेण साकं सा आगच्छति बहु कालात् अनन्तरं, कतिपयवर्षेभ्यः अनन्तरम्। अभिज्ञानशाकुन्तले तु गर्भिणी एव सा आगच्छति, तस्याः पुत्रः न जातः, पुत्रः गर्भे वर्तते इति परिवर्तनं कृतम्। एवम् एतादृशपरिवर्तनं नाटककारैः रसानुगुण्येन कर्तुम् उचितम् इति आनन्दवर्धनादयः प्राहुः। अतः अत्र सर्जनशक्तिः, भासस्य सर्जनशक्तिः एतत् सर्वं कल्पयति। अत एव सः मूलरामायणे अविद्यमानं प्रतिमाकथनमपि अत्र योजयामास। एवं प्रतिमागृहं वर्तते, राज्ञां प्रतिमाः तत्र स्थापिताः इति मूलरामायणे नास्ति, किन्तु अत्र तादृशदृश्यं योजितं स्वकल्पनया। एतत् सर्वमपि रसानुभवाय अतीव अनुकूलम्, अतः एवं कर्तुम् उचितम् इति भावनीयम्। एतत् सर्वं मनसि धृत्वा प्रतिमानाटकं तत्र द्रष्टव्यम्। अत्र आरम्भे एव अस्य रामस्य अभिषेकः निश्चितः इति
तादृशसन्दर्भे आरभ्यते। सीता भवः पातु सुमन्त्रतुष्टः सुग्रीवरामः सह लक्ष्मणश्च यो रावणार्यप्रतिमश्च देव्या विभीषणात्मा भरतोऽनुसर्गम् इति प्रथमपद्ये सूत्रधारेण कथ्यमाने सीता, सुमन्त्रः, सुग्रीवः, रामः, लक्ष्मणः, रावणः, विभीषणः, भरतः इति एतेषां नामानि यथा भवेत् तथा योजितवान्। किन्तु तत्र अर्थः न स्पष्टः। भरतः सीताभवः भरतः पातु, सः रक्षेत् इति वर्तते। तत्र भरतः इति यः देशं बिभर्ति सः भरतः। भरतशब्दस्य अवयवार्थः ग्राह्यः। तादृशः राजा पातु इति। सीताभवः इति क्षेत्रे लाङ्गलेन क्रियमाणा रेखा सीता इति कथ्यते। सीता इति शब्दस्य स एव अर्थः। तत्र तादृशसीतायाम् अस्याः लाभः जातः इति सीतायाः तादृशं नामकृतम्। अतः तादृशः राजा, तत्र सर्वेषां राज्ञामपि आधारभूता कृषिः। अतः कृत्वा सीताभवः भरतः पातु सुमन्त्रतुष्टः, उत्तमैः मन्त्रैः तुष्टः, सुमन्त्रतुष्टः। सुग्रीवरामः, शोभना ग्रीवा सुग्रीव, ग्रीवा इति कण्ठः कथ्यते। अतः सुग्रीवः रमयति इति रामः, सुग्रीवरामः। स श्रेष्ठेन कण्ठेन सर्वान् रमयति इत्यर्थः स्वीकर्तव्यः। सः लक्ष्मणश्च सर्वैः शुभलक्षणैः युक्तः लक्ष्मणः। लक्ष्मणः इत्यस्य लक्षणयुक्तः इत्यर्थः। सः लक्ष्मणश्च यो रावणार्यप्रतिमश्च, रावणारिः अप्रतिमः, रावणार्यप्रतिमः इति देव्या देव्या अप्रतिमः। विभीषणात्मा, विशेषेण भीषयति इति विभीषणः। तस्मात् विभीषणस्वरूपः सर्वानपि सः राजा स्वशक्त्या भाययति इति। अयम् अनुसर्गं, सृष्टिम् अनुसृत्य पातु सर्वान् अथवा सर्वं सर्गं सृष्टिं, सर्वां सृष्टिं पातु रक्षतु इत्यर्थः कथञ्चित् तत्र ग्राह्यः। मुख्यतया नाटके दृश्यमानानां पात्राणां सर्वेषामपि सूचना मुद्रालङ्कारेण दत्ता। तदा आरम्भे एव प्रतिहारी तत्र आगच्छति। प्रतिहारी ताञ्चुकीयं प्रति वदति, आर्या महाराजो देवासुरसङ्ग्रामेषु अप्रतिहतमहारथो दशरथः आज्ञापयति शीघ्रं भर्तृदारकस्य रामस्य राज्यप्रभावसंयोगकारकाः अभिषेकसंभाराः आनीयन्ताम् इति। रामस्य अभिषेकः इदानीं चिकीर्षितः, यवराज्याभिषेकः। तदर्थम् अपेक्षिताः संभाराः, आवश्यकानि वस्तूनि संभाराः इति कथ्यन्ते। अत एव इदानीं साम्बार् इत्यादि शब्दः तत्रैव सञ्जातः इति भाति। देवासुरसङ्ग्रामेषु अप्रतिहतमहारथः दशरथः आज्ञापयति शीघ्रं भर्तृदारकस्य रामस्य राज्यप्रभावसंयोगकारकाः अभिषेकसंभाराः आनीयन्ताम् इति। एवं रामाभिषेककथया एव नाटकस्य प्रारम्भः भवति। काञ्चुकीयः वदति, सर्वमपि सज्जं, पूर्वमेव अस्माभिः श्रुतं, यद्यत् कर्तव्यम् अभिषेकाय तत्सर्वं कृतमिति।
छत्रं सव्यजनं सनन्दिपटहं भद्रासनं कल्पितं न्यस्ता हेममयः सदर्भकुसुमास्तीर्थम्बुपूर्णा घटाः युक्तः पुष्यरथश्च मन्त्रिसहिताः पौराः समाभ्यागताः सर्वस्यास्ति हि मङ्गलं स भगवान् वेद्यां वसिष्ठस्थितः छत्रं तत्र अभिषेककाले श्वेतच्छत्रं धारणीयं भवति राज्ञः शिरसि अतः छत्रं सव्यजनं व्यजनं नाम चामररूपेण सव्यजनं सनन्दिपटहं तत्र पटः इति वाद्यविशेषः तदपि सिद्धं वर्तते भद्रासनं कल्पितं सिंहासनं भद्रं नाम मङ्गलं मङ्गलासनमपि तस्मै कल्पितं न्यस्ता हेममयाः घटाः सदर्भकुसुमाः कलशे दर्भाः कुसुमानि च निक्षेप्तव्यानि सदर्भकुसुमाः तीर्थाम्बुपूर्णाः तीर्थं नाम पवित्रं नद्यादिकं ततः आनीतं जलमपि तत्र घटेषु पूरितम् युक्तः पुष्यरथश्च तत्र रथेषु वैविध्यं वर्तते केचिद् रथाः युद्धोपयोगिनः तेषां स्वरूपमेव अन्यत् पुष्यरथः इति केवलं मङ्गलकार्यार्थम् उपयुज्यमानः रथः पुष्यरथः इति तादृश पुष्यरथः रामस्य आनयनाय सः अपि सिद्धः वर्तते अपि च मन्त्रिसहिताः पौराः समभ्यागताः पुरेषु भवाः पौराः नागराः इत्यर्थः नगरस्य जनाः ते सर्वे मन्त्रिभिः सह अत्र आगताः वर्तन्ते सर्वस्यस्य हि मङ्गलं स भगवान् वसिष्ठः कुलपुरोहितः सः वेद्यां सिद्धः उपविष्टः वेदी वेदिका वेदिकायां सः उपविष्टः वर्तते अतः यद्यत् मया कर्तव्यं तत्सर्वं निर्वर्तितम् इति काञ्चुकीयः प्रतिहार्यै वदति अपि च दशरथस्य कार्यं सः प्रशंसति इदानीं भूमिपालेन कृतकृत्याः कृताः प्रजाः रामाभिधानं मेदिन्यां शशाङ्कम् अभिषिञ्चता रामाभिधानं शशाङ्कं शशाङ्कः चन्द्रः शशाङ्कश्चन्द्रमाश्चन्द्रः इन्दुः कुमुदबान्धवः इत्यवरः शशः अङ्करूपेण यस्मिन् वर्तते सः शशाङ्कः शशः इति रैबिट् इति आङ्ग्लभाषायां कथ्यते सः प्राणी शशः इति कथ्यते चन्द्रस्य मध्ये शशरूपं कलङ्कं पश्यामः तस्मात् सः शशाङ्कः इति कथ्यते अयं रामः साक्षात् चन्द्र एव अत एव रामचन्द्रः इत्येव वाल्मीकिना प्रयुज्यते रामाभिधानं शशाङ्कं मेदिन्यां मेदिनी क्षितिः भूमिः भूमौ अभिषिञ्चता भूमिपालेन दशरथेन प्रजाः कृतकृत्याः कृताः कृतकृत्याः धन्याः कृताः इति ततः तत्र क्वचित् सीता तिष्ठति सीतायाः काचित् सखी अवदातिका इति तस्याः नाम सा किं कृतवती इति चेत् तत्र काचन तापसी वर्तते रेवा इति तस्याः तपोगृहात् वल्कलम् आनीतवती नाटककारस्य बुद्धिः कथं प्रवर्तते उत्तरत्र
सीतया रामेण च वल्कलानि धारणीयानि भवन्ति इति पूर्वमेव तत्र वल्कलस्य प्रवेशं करोति। सा अवधातिका वदति तत्र आर्यरेवायाः तपोगृहे यत् वल्कलम् आसीत् तत् वल्कलं मया आनीतं चौर्येण केवलं परिहासार्थम् इदं कृतं, न सत्यतया अपहर्तुम् इच्छा नास्ति, केवलं परिहासाय तथा कृतं। तत्रापि किं भवति, परिहासेनापि इमं वल्कलम् उपनयन्त्या मम एतावत् भयमासीत्। केवलं परिहासाय चौर्यं क्रियते, तथापि चौर्यकरणवेलायां यदि कश्चित् पश्येत् मम का स्थितिः भवति इति भयं भवत्येव। परिहासेनापि इमं वल्कलम् उपनयन्त्या मया उपनयन्त्याः मम एतावत् भयमासीत्। किं पुनर्लोभेन परधनं हरतः, यः लोभेन अन्येषां धनम् अपहरति तस्य मनसि कियत् भयं स्यात्। मया तु केवलं हासार्थम् इदं कृतम्, एतत् अपहरणीयम् इति भावना नास्ति, पुनः तस्यै दास्यते, तथापि तथा कुर्वाणया अपि मया भयम् अनुभूतं। वस्तुतः चौर्यं कुर्वतां मनसि कीदृशं भयम् उत्पद्येत इति वदति सा। सीता तां पश्यति, चेटीं प्रति वदति, अवधातिका परिशङ्कितवर्णेव दृश्यते, किन्नु खल्वेतत् इति। दूरादपि अवधातिकां दृष्ट्वा तस्याः भयं वर्तते खलु, एतादृशं चौर्यं कृतम् इति, तस्मात् तस्याः मुखे वैवर्ण्यं जातं। तद् दृष्ट्वा परिशङ्कितवर्णेव दृश्यते, किन्नु खलु एतत्, किं स्यात्, कारणं किं भवेदिति सीता चिन्तयति। चेटी वदति, भट्टिनी, सुलभापराधः परिजनो नाम, अपराधः भविष्यति। अतीव सुन्दरं वाक्यं, सुलभापराधः परिजनो नाम। सेवकाः सर्वदा अपराधं कुर्वन्त्येव, सुलभापराधः परिजनो नाम, सर्वत्रापि एतत् पश्यामः वयम्। अतः अपराधः भविष्यति, तया कोऽपि अपराधः कृतः स्यात्, अत एव तस्याः मुखे वैवर्ण्यं दृश्यते इति चेटी वदति। ततः आनयति तत् वल्कलं, किमानीतं, वल्कलमानीतं। एवं वा, पर्णशालायाः आनीतम्, एतत् न कर्तव्यमासीत्, निवर्तय, तत्रैव दत्त्वा आनय इति वदति सीता। भवतु, निवर्तयिष्यामि इति अवधातिका गन्तुमिच्छति। तिष्ठ, अहं मम शरीरस्योपरि इदं वल्कलं धारयित्वा किं मम शोभते वा न वा इति पश्यामि। स्त्रीणाम् अयं स्वभावः, यदा आपणं गच्छन्ति वस्त्राणि क्रेतुं, तदा एकैकमपि वस्त्रं गृहीत्वा तत् स्वशरीरस्य उपरि धारयित्वा दर्पणे पश्यन्ति, किं मम शोभते, मम न शोभते। तथा सीतायाः अपि, तिष्ठ तावत्, एकदा उपरि निक्षिप्य पश्यामि किं मम शोभते वा न वा इति। तथा अपि मम शोभते इति पृच्छति सीता। तदा चेटी वदति, सर्वशोभनीयं सुरूपं नाम, रत्नसदृशं वाक्यं।
सुरूपं यस्य रूपं सुन्दरं वर्तते तस्य वस्त्रं किमपि भवतु तत्सर्वमपि शोभते। सर्वशोभनीयं सुरूपं नाम। तत्र एतद्वाक्यात् स्फूर्तिं प्राप्य कालिदासः अभिज्ञानशाकुन्तले एकं पद्यं रचितवान् इति प्रतिभाति। तत्र शकुन्तलां पश्यति दुष्यन्तः, सा केवलं वल्कलं धारयति। तत्रापि पश्यन्तु वल्कलम्, अत्रापि सीता वल्कलं मम शोभते वा न वा इति पृच्छति। तत्रापि शकुन्तला तपोवनवासिनी वल्कलमेव धृतवती। वल्कलं धारयन्ती अपि इयम् अतीव शोभते इति सरसिजमनुविद्धं शैवलेनापि रम्यं मलिनमपि हिमांशोर् लक्ष्मीं तनोति इयम् अधिकमनोज्ञा वल्कलेनापि तन्वी किमिव हि मधुराणां मण्डनं नाकृतीनाम् इति वदति। तत्र सरसिजं कमलं शैवलेन, तत्र जले कानिचित् सस्यानि उत्पद्यन्ते स्वयं, तत्र शैवालम् इति कथ्यते। शैवलेनापि अनुगतं सरसिजं सुन्दरमेव भाति। सरसिजम् अनुविद्धं शैवलेनापि रम्यं मलिनमपि हिमांशोः लक्ष्मीं तनोति। यद्यपि चन्द्रे यः कलङ्कः दृश्यते शशरूपेण, सः कलङ्कः मलिनवर्णः, तथापि चन्द्रस्य शोभां वर्धयत्येव। मलिनमपि हिमांशोः लक्ष्मीं तनोति, कान्तिं विस्तारयति। इयं, तत्र तस्याः नाम तेन न ज्ञातं, काचित् तपोवनकन्यका, इयम् अधिकमनोज्ञा वल्कलेनापि तन्वी न चीनाम्बरं धारयति, न कौशेयं धारयति, न रत्नानि धारयति, केवलं वल्कलं धारयति, तथापि इयम् अधिकमनोज्ञा किमिव हि मधुराणां मण्डनं नाकृतीनां। मधुराणाम् आकृतीनां सर्वमपि मण्डनम् अलङ्करणम् एव। यत्किमपि दीयतां तद् अलङ्करणमेव भवति इति कालिदासः तत्र वदति। तस्य मूलम् अत्र वर्तते, सर्वशोभनीयं सुरूपं नाम इति। तदनन्तरं तस्याम् अवस्थायां रामः तत्र आगच्छति। पूर्वकथा का? रामः यौवराज्याभिषेकाय दशरथेन आहूतः। अतः भीरीशब्दः सर्वत्र आरब्धः। तत्र शब्दः जायते इति सीतादिभिरपि श्रुतं। का वार्ता इति सीता पृच्छति। किमर्थं भैर्यः नाद्यन्ते इति। दासी वदति, चेटी वदति, जनाः वदन्ति अभिषेकः इति। किन्तु ततः सहसा पटः शब्दः विरमति। किं कारणं स्यात्? आरम्भस्तु जातः, किन्तु नादः विरतः। कस्मात्? बहुवृत्तान्तानि राजकुलानि नाम इति सीतायाः वाक्यं। बहुवृत्तान्तानि राजकुलानि नाम। राजकुले इदानीं किं भविष्यति, उत्तरस्मिन् क्षणे किं भविष्यति इति वक्तुं न शक्यते। अस्मिन् क्षणे सः अधिकारस्थः, उत्तरक्षणे अधिकारभ्रष्टः कारागृहे तिष्ठति। एतत् सर्वम् इदानीमपि पश्यामः। अतः किमपि तत्र प्रवृत्तं स्यादिति। एवं सीता
तस्याः सख्यश्च यदा भाषन्ते तदा रामः तत्र आगच्छति। रामः आगमनवेलायामेव तत्र किं जातम्? अभिषेकाय सर्वं सन्नद्धं, किन्तु मंथरा तत्र आगता। मंथरा आगत्य दशरथस्य कर्णे किमपि उक्तवती। अभिषेकः सहसा विरतः। तां कथां रामस्य शब्देष्वेव वयं पश्यामः। आरब्धे पटहे स्थिते गुरुजने भद्रासने लंघिते राज्ञा फूय विसर्जिते मयि जनो धैर्येण मे विस्मितः। स्कंधोच्चारण नम्यमान वदन प्रचोदितोये घटे राज्ञा फूय विसर्जिते मयि जनो धैर्येण मे विस्मितः। स्वपुत्रः कुरुते पितुर्यदि वचः कस्तत्र भो विस्मयः इति रामः वदति। रामाभिषेकाय कीदृशी सिद्धता कृता, किं जायते स्म इति अत्र पश्यामः। आरब्धे पटहे वाद्यानि निनदितुम् आरब्धानि। आरब्धे पटहे स्थिते गुरुजने वसिष्ठादयः गुरुजनाः तत्र सिद्धाः स्थिताः मन्त्रान् पठितुम्। भद्रासने लङ्घिते तत्र सिंहासनं यत्र आरोढव्यं तदपि तत्र आगतं, तस्य समीपेपि सः आगतः। स्कंधोच्चारण नम्यमान वदन प्रच्योदितोये घटे। अभिषेकं कर्तुं घटः, जलपूर्णः घटः तस्य शिरसि उपरि वर्तते अभिषेकं कर्तुं। स्कंधम् उत्थाप्य ते तत्र जलं श्रावयितुम् इच्छन्ति। स्कंधोच्चारण नम्यमान वदन तस्य घटस्य वदनं तत्र नम्यते। प्रचोदितोये घटे तत्र तोयमपि चवति, तत् तोयमपि स्रवति। तदा राज्ञा फूय विसर्जिते मयि राजा राम स्थापय आगच्छ गच्छ स्वगृहम् इति मध्ये एव प्रेषितम्। राज्ञा आफूय विसर्जिते मयि रामः कमपि विकारम् अदर्शयित्वा स्थितप्रज्ञैव ततः गतः। तदा तस्य धैर्येण, रामस्य धैर्येण जनः विस्मितः। किन्तु रामः वदति स्वः पुत्रः कुरुते यदि पितुर्वचः, पितुः आज्ञां यदि तस्यैव पुत्रः अनुसरति चेत् तत्र विस्मयः कः? कस्तत्र भो विस्मयः इति रामस्य प्रवेशः। तदा सीतां दृष्ट्वा सीता पृच्छति, एवं पटः आरब्धः मध्ये विरतः कथम् इति। तत्र मंथरया मध्ये राज्ञः कर्णे किमपि कथितम्, अतः सः माम् आहूय विसृज्य प्रेषितवान्, अतः अभिषेकः नास्ति। प्रियं मे इति वदति सीता। आर्यपुत्र एव आर्यपुत्रः, महाराजे एव महाराजः। किमर्थमिति चेत् यदि रामः राजा भवति तदा महाराजः निवृत्तः वानप्रस्थाय वनं गच्छेत्। इदानीं महाराजे एव महाराजः भवति, आर्यपुत्र एव आर्यपुत्रः भवति, तस्मात् मम सन्तोषः एव इति वदति सीता। तदनन्तरं
तत्र ज्ञायते मम पिता माम् अभिषेकाय आदौ आहूतवान्। पित्रा एवम् आहूतः अहं किम् उक्तवान् इति तर्कय, त्वं तर्कय इति सीतामा। तर्कयामि, आर्येण किमपि अनुक्त्वा तस्य पादयोः पतितम् इति एवं तर्कयामि। तदा वदति रामः, अल्पं तुल्यशीलानि द्वन्द्वानि सृज्यन्ते। लोके दंपती सृज्येते विधिना, किन्तु पत्युः शीलमन्यत्, पत्न्याः शीलम् अन्यत्। पतिः अतीव उदारः भवति, सर्वमपि जनेभ्यः दातव्यमिति। पत्नी किं त्वं किं जानासि, न किञ्चित् दातव्यम् इत्येव वदति। कदाचित् पत्नी तादृशी विदुषी भवति, कविः भवति, पतिः अज्ञः तिष्ठति। तुल्यशीलानि द्वन्द्वानि अतीव अल्पं सृज्यन्ते। लोके विरलम्, अतीव विरलम् एतत्, किन्तु आवयोः विषयः तथैव सम्यगेव वर्तते। अहं तथैव किमपि अनुक्त्वा पितुः पादयोः पतितः। तत्र भासेन एकः श्लोकः लिख्यते, तादृशः प्रतिभाशाली एव तादृशं श्लोकं रचयितुं शक्तः। समं बाष्पेण पतता तस्योपरि ममाप्यथः, पितुर्मे क्लेदितौ पादौ ममापि क्लेदितं शिरः। कीदृशं दृश्यं! दशरथः तत्र स्थितः, रामः तस्य पादयोः पतितः। रामस्य बाष्पाः नयनाभ्यां निसृताः पितुः पादयोः पतन्ति। पितुरपि तादृशी एव भावना, तस्य अश्रूणि रामस्य शिरसि पतन्ति एकस्मिन्नेव क्षणे। समं बाष्पेण पतता तस्य उपरि ममाप्यथः, पितुर्मे पादितौ क्लेदितौ पादौ ममापि क्लेदितं शिरः। तत् वर्णयति कथम् अभिषेकस्य विघ्नः जातः इति। शत्रुघ्नलक्ष्मणगृहीत घटे अभिषेके भरतः एकः नास्ति, शत्रुघ्नः लक्ष्मणः इति द्वावपि भ्रातरौ स्तः। तौ अभिषेकाय घटं गृहीतवन्तौ। शत्रुघ्न लक्ष्मण गृहीत घटे अभिषेके छत्रे स्वयं नृपतिना रुदता गृहीते। भाव अतिशयेन तादृशी स्थिति। संभ्रान्तया किमपि मंथरया च कर्णे राज्ञः शनैरभिहितम्। मंथरा तत्र आगत्य दशरथस्य कर्णे किमपि अभिहितवती, सा उक्तवती, न चास्मि राजा उत्तरक्षणे एव मम राजत्वं दूरं गतं, मम राजत्वं नास्ति। कैकेय्याः प्रयाचनां सा उक्तवती, कैकेय्या अभिहितं राज्यं भरतस्य, भरतस्यैव अभिषेचनं कर्तव्यं, रामः वनं गच्छेत् इति
ततया अभिहितम् अतः रामः अभिषेकात् निवृत्य अत्र आगतः। मैथिली किमर्थं विमुक्तालङ्कारासि तत्र किम् इति चेत् रामः केवलं ज्ञातवान् स्वस्य राज्याभिषेकः स्थगितः इति, किन्तु न जानाति वनगमनं कर्तव्यमिति। राजा केवलम् अमुं विससर्ज त्वं राजा न भवसि अभिषेकः विरम्यताम् इत्युक्त्वा सम्प्रेषयामास। अद्यापि रामः वनं प्रति गन्तव्यमिति न जानाति। अतः किन्तु एतादृशसन्दर्भे तत्र वल्कलधारणादि कारणात् सीता आभरणानि न धृतवती। अतः पृच्छति मैथिली किमर्थं विमुक्तालङ्कारासि अलङ्क्रियताम् अहम् आदर्शं धारयिष्ये। तत्र पत्न्याः अलङ्कारे साहाय्यं कर्तुं पतिः पुरस्तात् आदर्शं दर्पणं धारयति। अहम् आदर्शं धारयिष्ये। तदा पश्यति तस्याः वल्कलधारणं तदा पश्यति रामः। आदर्शे वल्कलानीव किमेते सूर्यरश्मयः हसितेन परिज्ञातं क्रीडेयं नियमस्पृहा। आदर्शे पश्यति तस्याः वल्कलः तत्र दृश्यते। किम् एते सूर्यरश्मयः पुनः पश्यति वल्कलाः एव। अतः किमेते वल्कलाः एव। ओहो, किन्तु सीता हसति, हसन्मुखी सीता। अतः एतादृशवल्कलधारणं केवलं परिहासार्थम् इति मया ज्ञायते। क्रीडेयं नियमस्पृहा, इयं नियमस्पृहा, नियमस्य अपेक्षा केवलं क्रीडार्थं त्वया क्रियते, न तु वास्तवम् इति सः वदति। पुनः पृच्छति मैथिली किमिदम् इक्ष्वाकूणां वृद्धालङ्कारः त्वया धार्यते। इक्ष्वाकूणां वंशे वार्धके प्राप्ते वृद्धत्वे राजानः तेषां पत्न्यः वल्कलधारणं कृत्वा वानप्रस्थार्थम् अरण्यं गच्छन्ति स्म। वृद्धत्वे तत् शोभते। वृद्धालङ्कारः इदानीमेव त्वया धार्यते खलु, किमर्थम् इति पृच्छति रामः। तस्मिन्नेव क्षणे हा हा महाराजः इति उच्चैः ध्वनिः श्रूयते। नेपथ्ये उच्चैः श्रूयते हा हा महाराजः। रामः वदति नारीणां पुरुषाणां च निर्मर्यादो यदा ध्वनिः सुव्यक्तं प्रभवामीति मूले दैवेन ताडितं। विधिः सर्वसमर्थः, सः विधिः संदर्भं दृष्ट्वा मूले एव छेदं कृतवान्, किमपि अत्याहितं जातं तत्र। अत एव एवं निर्मर्यादः, मर्यादारहितः, सीमातीतः ध्वनिः स्त्रीणां पुरुषाणां च अत्र उत्थितः इति रामः वदति। तदा काञ्चुकीयः प्रविश्य उच्चैः वदति परित्रायतां परित्रायतां कुमारः, रक्षतु कुमारः, रक्षतु कुमारः। आर्य कः परित्रातव्यः, कस्य परित्राणं कर्तव्यं, कस्य कष्टं जातम् इति रामः पृच्छति। काञ्चुकीयः वदति महाराजः, महाराजः परित्रातव्यः। महाराज इति
नुनु वक्तव्यम् एक शरीर संक्षिप्ता पृथिवी रक्षितव्येति। महाराजः इति एकः वर्तते, न सः न केवलं साधारणः मनुष्यः, अपि तु सकला पृथिवी एकस्मिन् शरीरे संपिण्डिता वर्तते महाराजे। महाराजः रक्षितव्यः इति चेत् समस्ता पृथिवी रक्षितव्या इत्येव अभिप्रायः खलु। का वार्ता अथ कुत उत्पन्नोऽयं दोषः, कथम् अयं दोषः उत्पन्नः? काञ्चुकीयः आलोच्य वदति, स्वजनात्, न शत्रुभ्यः न अन्यस्मात् कारणात्, स्वजनादेव। स्वजनादिति रामस्य दुःखं भवति। हन्त नास्ति प्रतीकारः। अन्यजनेभ्यः यदि विपत् आगच्छति तन्निवारणोपायः अस्ति, किन्तु स्वजनाः एव, स्वस्यैव जनाः यदा एवं कुर्वन्ति तत्र प्रतीकारः कः? शरीरे अरिः प्रहरति, अरिः शत्रुः केवलं शरीरे एव प्रहारं करोति, हृदये स्वजनस्तथा। स्वजनः यदा प्रहारं करोति तदा हृदयम् उद्दिश्य एव प्रहारं करोति, अन्तः हृदये एव प्रहारं करोति। कस्य स्वजनशब्दो मे लज्जाम् उत्पादयिष्यति? स्वजनः स्वजनः इति एतावत्पर्यन्तं यत्र अस्माकं विश्वासः आसीत् सः स्वजनः एव एवं करोति इति चेत् लज्जास्पदमिदम्। कस्य स्वजनशब्दः लज्जां मम उत्पादयति? नाम कः स्वजनः एतादृशं प्रहारं कृतवान् इति रामः पृच्छति। तत्र भवत्याः कैकेय्याः अयं प्रहारः तत्र भवति इत्यस्य पूज्या इत्यर्थः। अत्र भवांस्तत्र भवान् इति पूज्ये। अस्माकं पुरस्ताद् यः पूज्यः वर्तते तद्विषये अत्र भवान् इति वक्तव्यम्। अत्र भवान् वसिष्ठः। यदा अस्माकं पुरस्तात् नास्ति क्वापि वर्तते तदा तत्र भवान् इति। स्त्रीषु तत्र भवति अत्र भवति इति। एवञ्च तत्र भवत्याः कैकेय्याः, यदा कैकेय्याः नाम शृणोति तदा रामः वदति, तर्हि तेन हि उदर्केण गुणेन भवितव्यम्। यदि माता कैकेयी किमपि कृतवती तत्र शुभम् उद्दिश्यैव करोति। उदर्केण गुणेन भवितव्यम्। उदर्कः इति शब्दः, को नाम उदर्कः? अमरकोशे कथ्यते उदर्कः फलमुत्तरम्। उत्तरकाले जायमानं फलम् उदर्कः इति कथ्यते। अतः कैकेयी यदि किमपि कृतवती तर्हि उत्तरत्र मङ्गलं भविष्यति इति दृष्ट्या एतत् कृतवती। सा अन्यथा प्रहारं न करोति इति कैकेय्यां रामस्य तादृशः विश्वासः। सा माता कैकेयी कदापि दारुणं न करोति इति। किन्तु काञ्चुकीयः वदति, कुमार अलम् उपहतासु स्त्रीबुद्धिषु स्वम् आर्जवम् उपनिक्षेप्तुम्। स्त्रीबुद्धयः, स्त्रीबुद्धिः प्रलयान्तिका। उपहतासु स्त्रीबुद्धिषु तथा अतीव हीनासु स्त्रीबुद्धिषु
कैकेय्याः बुद्धिः तादृशी वर्तते। किन्तु तत्र भवान् रामः स्वम् आर्जवं ऋजुत्वं, रामः सदा ऋजुमार्गेण गच्छति, अतः स्वम् आर्जवं कैकेय्याः बुद्धौ अपि आरोप्य उत्तरत्र शुभं भविष्यति, तदर्थमेव तया किञ्चित् कृतम् इति तस्यां गुणं पश्यति। तदा रामः वदति, यस्या शक्रसमो भर्ता मया पुत्रवती च या फले कस्मिन् स्पृहा तस्याः येन अकार्यं करिष्यति। शक्रसमः, शक्रः इति इन्द्रः, इन्द्रस्य नाम शक्रः इति। शक्रसमः, इन्द्रसमः भर्ता वर्तते दशरथः। मया पुत्रवती च सा, यद्यपि रामः कौसल्यायाः पुत्रः, तथापि तिस्रः अपि मातरः मातृत्वेन समानतया गण्यन्ते स्म रामेण। अतः कैकेयी अपि स्वमाता इत्येव गणना। मया सा पुत्रवती, सा तस्याः उद्देशः कः भवेत्? फले कस्मिन् स्पृहा तस्याः येन अकार्यं करिष्यति। तया किमन्यदपेक्षितम्? इन्द्रसमः भर्ता वर्तते, राम सदृशः पुत्रः वर्तते, किमर्थं सा अकार्यं करिष्यति? सा अकार्यं न करिष्यति इत्येव रामस्य भावना। तदा अयं काञ्चुकीयः वदति, तस्या एव खलु वचनात् भवदभिषेको निवृत्तः। मंथरा आगत्य कैकेय्याः वचनं दशरथस्य कर्णे उक्तवती, अत एव अभिषेकः निवृत्तः। एवं सत्यपि त्वं कैकेयी मम माता, कैकेयी सर्वदा शुभमेव करिष्यति इति वदति। कथमिदम् इति तदा रामः वदति, आर्य गुणाः खल्वत्र, तया यत् कृतं तेन गुणाः एव मम। किमर्थमिति चेत् वनगमननिवृत्तिः पार्थिवस्यैव तावत् मम पितृपरवत्ता बालभावः स एव नवनृपति विमर्शे नास्ति शंका प्रजानाम् अथ च न परिभोगैः वंचिताः भ्रातरो मे। इदानीं यदि अहं राजा स्यां तदा दशरथेन वनं गन्तव्यम् आसीत्, वानप्रस्थम् उद्दिश्य। वनगमन निवृत्तिः जाता पार्थिवस्य, वनगमन निवृत्तिः पार्थिवस्यैव तावत् मम पितृपरवत्ता, पित्राधीन्यं, पितुः अहम् अधीन एव भविष्यामि, अतः बालभावस्य एव। तस्मात् सर्वदा क्रीडासु अहं भवितुं शक्नोमि, सीतया साकं कालं नयामि, राज्यभारः मम स्कन्धे न भविष्यति, अतः गुण एव। नवनृपति विमर्शे नास्ति शंका प्रजानां। दशरथस्य शासनं तु सर्वैः ज्ञातमेव, अतः तत्र विमर्शस्य अपेक्षा नास्ति, एवमेव सम्यक् शास्ति अस्माकं महाराजः इति चिन्तयन्ति। यदि नूतनः कश्चन रामो वा भरतो वा यदि राजा भविष्यति, अस्य रीतिः का, कथम् अस्मान् पालयिष्यति इति चेत् तेषां चिन्ता स्यात्। इदानीं प्रजानां चिन्ता नास्ति, अतः मम भ्रातरः परिभोगैः न वंचिताः, तेपि स्वयं बालभावेन सम्यक् परिभोगान् अनुभवितुम् अर्हन्ति। अथ च काञ्चुकीयः वदति कोपेन, अथ च तया अनाहूतोपस्थितया भरतो अभिषिच्यतां राज्ये इत्युक्तम्। अत्राप्यलोभः न केवलं रामस्य अभिषेकः विरमयितव्यः इति सा उक्तवती, अपि तु भरतः अभिषिच्यतां राज्ये इति सा उक्तवती। तस्याः लोभः नास्ति वा?
राज्यलोभेन खलु तया एतत् कृतं। तदा रामः वदति, आर्य, भवान् खलु अस्मत्पक्षपातादेव न अर्थम् अवेक्षते। मयि तव पक्षपातः, अतः मम राज्यं नास्ति, ममाभिषेकः नास्ति इति त्वम् अन्यथा चिन्तयसि। वस्तुतस्तु यत् कर्तव्यं तदेव तया कृतं। तत्र वदति, शुल्के विपणितं राज्यं पुत्रार्थे यदि याच्यते तस्याः लोभः नास्माकं भ्रातृराज्यापहारिणां। पूर्वमेव कैकेय्याः विवाहसमये एव शुल्के विपणितं राज्यम् एतद् विक्रीतमेव दशरथेन कैकेयी विवाहसमये एव, अन्यथा सा तस्य पाणिं न गृह्णीयात्। अतः शुल्के विपणितं राज्यं पुत्रार्थे तया याचितं, तस्याः किं लोभः। वयं वस्तुतः दोषः मया कृतः। राजा यदा यौवराज्ये अभिषिञ्चामि इति उक्तवान् तदा मया तथा न कर्तव्यमासीत्, अङ्गीकारः न दातव्यः आसीत्। नास्माकं भ्रातृराज्य अपहारिणाम्, अहं भ्रातृराज्य अपहारी भवामि। किमर्थमित्येत् पूर्वमेव विवाहकाले एव कैकेय्यै प्रतिज्ञातं, तस्मात् भरतस्यैव इदं राज्यं। त्वं मम पक्षपातात् एवं सत्यं न पश्यसि। शोकादवचनात् राज्ञा हस्तेनैव विसर्जितः किमप्यभिमतं मन्ये मोहञ्च नृपतिर्गतः। तया कैकेय्या न केवलं भरतस्य अभिषेचनं कर्तव्यमिति उक्तं, ततः परं किमपि उक्तम्। अत एव दशरथः मोहं गतः। भरताय राज्यं दातव्यमिति उच्यते चेदपि सः सहेत, किन्तु रामः 14 वर्षाणि अरण्यं गच्छेत्, वल्कलधारी भूत्वा गच्छेत् इति तया काञ्चुकीयः अपि सम्यक् न जानाति। तया किमपि अभिहितं, ततः राजा मोहं गतः। एतस्मिन् क्षणे एव नेपथ्ये लक्ष्मणस्य प्रवेशः भवति। लक्ष्मणः वदति, तेन सर्वं ज्ञातं, कैकेयी भरतस्य अभिषेकम् इच्छति, न तावदेव अपि तु रामस्य वनगमनमपि इच्छति इति लक्ष्मणेन ज्ञातम्। अतः लक्ष्मणस्य महान् क्रोधः। यदि न सहसे राज्ञो मोहं धनुस्पृश मा दयाम्। स्वजननिभृतः सर्वोप्येवं मुहुः परिभूयते, अथ न रुचितं मुञ्चत्वं माम् अहं कृतनिश्चयो युवति रहितं लोकं कर्तुं यतश्चलिता वयम् इति कोपेन रौद्ररूपेण वदति। राज्ञः मोहं यदि न सहसे तदा क्षमा दया न आश्रयणीया, अपि तु धनुः स्वीकरणीयम्। धनुषा इदानीं राज्यं वशीकर्तव्यम्। स्वजननिभृतः, स्वजनेषु विश्वस्तः सर्वः अपि अस्मिन् लोके एवमेव परिभूयते, परिभवं प्राप्नोति। एते अस्माकं स्वजनाः, एते मित्राणि, एते विश्वस्ताः इति यस्य बुद्धिः जायते सः सर्वैरपि
वञ्च्यते, अतः त्वमपि वञ्चितोऽसि। अथ न रुचितम् एतत् सर्वं तुभ्यं न रोचते किम्? मुञ्च त्वं माम् आज्ञापय। अहं कृतनिश्चयो युवतिरहितं लोकं कर्तुं। कैकेयी अस्मिन् लोके न जाता इति अहं दर्शयिष्यामि। युवतिरहितं लोकं कर्तुम् अहं कृतनिश्चयः। यतः यया वयं चलिताः, वयं वञ्चिताः, तां नाशयिष्यामि। सीता एतत् श्रुत्वा आश्चर्यम् अनुभवति। राजा मोहं गतः। अस्मिन् सन्दर्भे अस्माभिः सर्वैः रोदनं कर्तव्यम्। रोदितव्ये काले अयं सौमित्रिः धनुः अपेक्षते। रोदितव्ये काले सौमित्रिणा धनुर्गृहीतम्। अपूर्वः खलु अस्य आयासः। तदा रामः वदति, सुमित्रा मातः भासस्य नाटकेषु अयं विशेषः, अन्यत्र न पश्यामि, कस्मिन्नपि नाटके न दृष्टवान्। मातृनाम्ना पुत्रस्य आह्वानं। रामं कौसल्या मातः इति वदन्ति। कौसल्या माता यस्य सः, कैकेयी मातः इति भरतं प्रति, सुमित्रा मातः इति लक्ष्मणं प्रति। अयं विशेषः अत्र दृश्यते। तस्मात् रामः वदति, सुमित्रा मातः किमिदं? सुमित्रायाः पुत्रा किमिदम् इत्यर्थः। कथं कथं किमिदं नाम? इदानीमपि किमिदं किमिदम् इति पृच्छसि। क्रमप्राप्ते हृते राज्ये भुवि शोच्यासने नृपे इदानीमपि संदेहः क्षमा निर्मनस्विता तव बुद्धिमेव न जानामि। क्रमप्राप्तं राज्यम् अस्माकं वंशे ज्येष्ठः पुत्रः राज्यं लभते इति वर्तते। तथा क्रमेण प्राप्ते राज्ये तया हृते अपहृतेपि नृपे च शोच्यासने एतादृशस्थितौ तस्मिन् वर्तमाने इदानीमपि युद्धाय सिद्धः न भवसि। इदानीमपि संदेहः किं कर्तव्यं, कस्मादेवं जातम् इति संदेहः। क्षमा सर्वत्रापि यः कोऽपि यत्किमपि अपराध्यतु अस्माभिः क्षमा दातव्या इति अभिप्रायो वा? निर्मनस्विता, लोके अहं किमपि नापेक्षे, वैराग्यं वा तव? मन एव नास्ति वा? का स्थितिस्तव इति लक्ष्मणः पृच्छति। सुमित्रा मातः अस्मद्राज्यपरिभ्रंशो भवतः उद्योगं जनयति। आहा, अपण्डितः खलु भवान्? भरतो वा भवेद्राजा वयं वा ननु तत्समम्। यदि तेष्टि धनुष्लाघा स राजा परिपाल्यताम्। धनुषि मम शक्तिः वर्तते, शरसन्धाने मम नैपुण्यमस्ति इति चेत् इदानीं कष्टे विपद्यमानः अस्माकं पिता राजा रक्ष्यताम्। तत्परित्यज्य यस्य कस्य विषये त्वं क्रोधं दर्शयसि, केन साकं युद्धं कर्तुम् इच्छसि? किमर्थं धनुर्गृहीतम्? रामः तथैव वदति। भरतो वा भवेद् राजा वयं वा, सर्वं सममेव। न शक्नोमि रोषं धारयितुम्। एतादृशं राजानं क्वापि अहं न दृष्टवान्।
न शक्नोमि रोषं धारयितुं। भवतु भवतु गच्छामस्तावत्। अत्र रामेण साकं सम्भाषणे किमपि प्रयोजनं नास्ति। अहमेव किञ्चित् करिष्यामि, गच्छामस्तावत्। सुमित्रामातः इतस्तावत्। क्षमा वर्तताम्, अत्र आगच्छ, इतस्तावत्। भवतः स्थैर्यम् उत्पादयता मयैवम् अभीतम्। उच्यतामिदानीं तव अभिप्रायः कः? मया किं कर्तव्यमिति तव अभिप्रायः? अत्र भाषणस्य प्रयोजनं नास्ति, वयं गच्छामः इति वदसि खलु। मया किं कर्तव्यं? ताते धनुर्नमयि सत्यमवेक्षमाणे मुञ्चानि मातरि शरं स्वधनं हरन्त्या दोषेषु बाह्यम् अनुजं भरतं हनानि किं रोषणाय रुचिरं त्रिषु पातकेषु। त्वं मां किं कारयितुम् इच्छसि? मया किं कर्तव्यं? किं सत्यरक्षणार्थं स्थितं पितरम् अहं हनानि, तस्य हननं कर्तव्यं। तं मारयामि वा पितरं दशरथं? तेन अन्यः कोऽपि अपराधः न कृतः, केवलं सत्यं रक्षितुम् इच्छति, प्रतिज्ञा एवं कृता, अतः तत् पालनं कर्तव्यमिति इच्छति। तदर्थं सः हन्तव्यो वा? मातरि कैकेय्यां किं शरं मुञ्चानि, तया किं कृतं? स्वधनं गृहीतवती। पूर्वकाले एव तस्याः विवाहकाले एव इदं राज्यं तस्यै दत्तं, तत् सा स्वीकरोति। तत् तस्याः कोऽपराधः? न कोऽप्यपराधः अस्ति। दोषेषु बाह्यमनुजं भरतं हनानि। भरतः एतत् किमपि न जानाति। दूरे केकयदेशे सः वर्तते, तेन किमपि न ज्ञातम्। इदानीं भरतः राज्यं स्वीकरिष्यति इति कृत्वा तम् अहं हनामि किम्? एतेषु त्रिषु पातकेषु तुभ्यं किं पातकं रोचते तद्वद, अहं तदेव करिष्यामि। त्रीणि पापानि सन्ति: पितृहननं, मातृहननं, भ्रातृहननम् इति। तत्र तुभ्यं किं रोचते तद्वद। आधिक अस्मान् अविज्ञाय भाषसे उपालभसे। उपालम्भः निंदा। अस्मान् तथा निंदसि, स्व अभिप्रायम् अज्ञात्वा निंदसि। यत्कृते महति क्लेशे राज्ये मे न मनोरथः। वर्षाणि किल वस्तव्यं 14 वने त्वया। त्वया एतत् न ज्ञातं, केवलं राज्यं स्वीकृतमिति त्वं चिन्तयसि। तया कैकेय्या नैतावदेव प्रार्थितम्, अपि तु त्वया 14 वर्षपर्यन्तं क्षीर जटाधारिणा वने वस्तव्यम् इत्यपि तया प्रार्थना कृता। इदानीमपि तव तत्सर्वं सम्यगेव भाति किम्? राज्ये लक्ष्मणस्य वाक्, यत्कृते महति क्लेशे राज्ये मे न मनोरथः। वर्षाणि किल वस्तव्यं 14 वने त्वया। आहा, अत्र मोहमुपगतस्तत्र भवान् अन्त। तत्र भवान् दशरथः एतत् श्रुत्वा, मम वनगमन याचनां श्रुत्वा मोहम् उपगतः किम्? हन्त निवेदितम् अप्रभुत्वं। मैथिली मङ्गलार्थेन या दत्तान् वल्कलांस्तावदानय करोम्यन्यैर्नृपैर्धर्मं नैवाप्तं नोपपादितम्। अवदातिका केवलं परिहासाय मङ्गलार्थं वल्कलानि आनीतवती।
तानि वल्कलानि मह्यं देहि अहं धारयामि इदानीं वनगमनाय एतदेव अनुकूलं भविष्यति इति वदति। अन्यैः नृपैः अयं धर्मः न पालितः। अन्ये राजानः वार्धके वानप्रस्थाय वल्कलं धृत्वा गच्छन्ति स्म। अहं तु यौवने एव अन्यैः अकृतं धर्मम् अहं करिष्यामि। मैथिली किमिदं व्यवस्थितं? मैथिली स्वयं तानि वल्कलानि सम्यक् धारयति। किमिदं व्यवस्थितं? किं कर्तुम् उद्यतासि त्वं? ननु सहधर्मचारिणी खलु अहं। यदा त्वया वनं गन्तव्यं मयापि तथा गन्तव्यम्, अतः वल्कलानि धारयामि। लक्ष्मण वार्यतामेयं। तत्र वनगमनम् अतीव दुष्करम्। इयं सीता आशैशवात् राजसौधेषु उषितवती। वनवासकष्टं न जानाति। वल्कलं धारयामि, अहमपि वनं गच्छामि इति चिन्तयति। इयं वार्यताम्। लक्ष्मणः वदति, आर्य नोत्सहे श्लाघनीये कार्ये वारयितुम् अत्र भवति। अत्र भवति सीतां, पूज्यां सीतां श्लाघनीये कार्ये प्रवृत्ताम्। यदा पतिः वनं गच्छति तदा अहमपि वनं गच्छामि इति यदा वदति तदा श्लाघनीये कार्ये सा प्रवृत्ता। तां वारयितुं नोत्सहे मम उत्साहः नास्ति। तत्र उदाहरणं ददाति। अनुसरति शशाङ्कं राहुदोषेऽपि तारा पतति च वनवृक्षे याति भूमिं लता च त्यजति न च करेणुः पंकलग्नं गजेन्द्रं व्रजतु चरतु धर्मं भर्तृनाथा हि नार्यः। शशाङ्कः ग्रहणकाले राहुणा ग्रस्तः। तदानीमपि तस्य भार्या तारा तेन साकमेव वर्तते, न त्यजति। अनुसरति शशाङ्कं राहुदोषेऽपि तारा पतति च वनवृक्षे याति भूमिं लता च। वृक्षः पतितः इति लता न तिष्ठति, अपि तु वृक्षेण साकं लतापि पतति। करेणुः वारणस्त्री गजी यदा गजः पङ्के निमग्नः तदा तं त्यक्त्वा न गच्छति, सापि तत्रैव तिष्ठति। त्यजति न च करेणुः पङ्कलग्नं गजेन्द्रं। तस्मात् सीतापि त्वया साकं वनं व्रजतु, गच्छतु, धर्मं चरतु। व्रजतु चरतु धर्मं। किमर्थमिति चेत् भर्तृनाथा हि नार्यः। भर्ता एव नाथः। तस्मात् भर्तृनाथा हि नार्यः। तस्मात् तां वारयितुं नेच्छामि। तस्मिन् क्षणे चेटी आगच्छति। सा वदति, आर्या रेवा विज्ञापयति, अवदातिकया चौर्येण किमपि वल्कलम् आनीतं, किन्तु तत् पूर्वम् अस्माभिः उपयुक्तम्। इदानीं नूतनाः अनुपयुक्ताः अन्येन केनापि अस्पृष्टाः वल्कलाः सन्ति। ते वल्कलाः प्रेषिताः, स्वीक्रियताम् इति सा प्रेषितवती। तदा इमे अपरा अननुभूता वल्कलाः निर्वर्त्यतां तावत् किल प्रयोजनम् इति। तदा रामः वदति, भद्रे आनय, एषा
सीता पूर्वमेव सन्तुष्टा, पूर्वमेव वल्कलं प्राप्तवती। वयम् अर्थिनः, वयं याचकाः, अस्मभ्यं देहि इति। एवं रामः तद् गृहीत्वा धारयितुं प्रयतते। लक्ष्मणः वारयति। नियोगात् भूषणात् माल्यात् सर्वेभ्योर्धं प्रदाय मे चीरम् एकाकिना बद्धं चीरे खल्वसि मत्सरी। एतावत् पर्यन्तं रामः यद्यद् अलभत तस्य अर्धं लक्ष्मणाय ददाति स्म। एकं फलं वा वस्त्रं वा जलं वा यत्किमपि। नियोगात् भूषणात् माल्यात् सर्वेभ्यः अर्धं प्रदाय मे प्रदाय क्षीरम् एकाकिना धृतं, क्षीरम् एकाकिना बद्धम्। अस्मिन् विषये मत्सरः तव कथं, किमर्थं मया साकं संविभागं न करोषि इति। रामः सीतां दृष्ट्वा वदति, मैथिली अयं वार्यताम्। सौमित्रे प्रीत्या वदति, निवर्त्यतां किल। आर्ये त्वं मम गुरोः रामस्य पादसेवां कर्तुं वनं गच्छसि। ममापि अवकाशः अस्ति। गुरोर्मे पादशुश्रूषां त्वमेका कर्तुमर्हसि, कर्तुमिच्छसि। अस्तु, तवैव दक्षिणः पादः, सव्यः पादः तदास्तु मे। एकं पादं त्वं गृहाण, दक्षिणं पादं त्वमेव सेवस्व, वामं पादम् अहं सेविष्ये, तदर्थम् अवकाशं देहि। तदा सीता वदति, दयताम् आर्यपुत्रः, आर्यपुत्र दयां दर्शय। सौमित्रावपि सन्तप्यते सौमित्रिः। तदा अङ्गीकृत्य वल्कलं ददाति लक्ष्मणाय रामः। तपः सङ्ग्रामकवचं नियमद्विरदाङ्कुशः खलीनम् इन्द्रियाश्वानां गृह्यतां धर्मसारथिः। वल्कलं नाम किं? तपः सङ्ग्रामकवचं। तपः एव, तपस्या एव सङ्ग्रामः, युद्धं। यदा युद्धं प्रति गच्छन्ति तदा कवचं धारयन्ति, तथा तपसे यदा गन्तव्यं तदा वल्कलं धारणीयं कवचवत्। तपः सङ्ग्राम कवचम्। नियमद्विरदाङ्कुशः, यः नियमः पालयितव्यः स एव द्विरदः, गजः इति। द्वौ रदौ यस्य सः द्विरदः इति। द्विरदस्य अंकुशवत् भवति वल्कलः। खलीनम् इन्द्रिय अश्वानाम्, इन्द्रियाण्येव अश्वाः, तेषां खलीनं, तस्य ग्रहणरज्जुः तत्र वर्तते। लगामु इति कन्नडभाषायां कथयन्ति। तत् खलीनम् इति कथ्यते। खलीनम् इन्द्रियाश्वानां गृह्यतां धर्मसारथिः इति वल्कलं ददाति। श्रुतवृत्तान्तैः पौरैः सन्निरुद्धो मार्गः मैथिली अपनीयताम् अवगुण्ठनम्। सर्वैः ज्ञातं रामः वनं गच्छति इति, अतः जनाः मार्गे सन्निरुद्धाः। उत्सरन्तु आर्याः उत्सरन्तु इति मार्गः तत्र दीयते। तदा रामः वदति मैथिलीं प्रति, तया मुखे अवगुण्ठनं धार्यते बहिः गमनवेलायाम्, अवगुण्ठनम् अपसार्यताम् इति। किमर्थमिति, भो भोः पौराः शृण्वन्तु शृण्वन्तु भवन्तः, स्वैरं हि पश्यन्तु कलत्रमेतत् बाष्पाकुलाक्षैर्वदनैर्भवन्तः, निर्दोषदृश्या हि भवन्ति नार्यः, यज्ञे विवाहे व्यसने वने च। एतेषु चतुर्षु स्थलेषु स्त्रीदर्शनं न दोषाय। यज्ञे विवाहे व्यसने
वने च तस्मात् इदानीं वनं प्रति गम्यते अतः सर्वेपि जनाः सीतां पश्यन्तु अवगुण्ठनम् अपसार्यताम् इति वदति। तदा काञ्चुकीयः आगच्छति, कुमार न खलु गन्तव्यम्, एष हि महाराजः श्रुत्वा ते वनगमनं वधूसहायं सौभ्रातृव्यवसितलक्ष्मणानुयात्रम् उत्थाय क्षितितलरेणुरूषिताङ्गः कान्तारद्विरदैव उपयाति जीर्णः। तव वनगमनं श्रुत्वा तदपि वधूसहायं, वधूः सीता, सीता सहायेन रामेण वनं गम्यते। सौभ्रात्रं व्यवसित लक्ष्मण अनुयात्रम्, शोभनः भ्राता सुभ्राता, सुभ्रातुः भावः सौभ्रात्रं, तादृश सौभ्रात्रेण अयं लक्ष्मणः अपि वनगमने व्यवसितः। एतादृशं तव गमनं श्रुत्वा कान्तारद्विरदैव वनगजैव क्षितितलरेणुरूषिताङ्गः, क्षितितले ये रेणवः, याः धूलयः, तादृशधूलिभिः रूषिताङ्गः, परिकीर्णाङ्गः, परिकीर्णशरीरः तव पिता उत्थाय, कथमपि उत्थाय अत्र उपयाति, तस्मात् न गन्तव्यम्। रामः तत् नेच्छति, लक्ष्मणः तत् नेच्छति। इदानीं पिता यदि आगमिष्यति तदा अस्माकं गमनं सः निरुणद्धि इति कृत्वा वयं गच्छामः। अस्मासु द्रष्टव्यं किमस्ति, चीरमात्रोत्तरीयाणां किं दृश्यं वनसा व्यवसायेन वनवासिनां, गतेषु अस्मासु राजानः शिरस्थानानि पश्यतु। यत्र वयम् अभूम तादृशं स्थलं पश्यतु, अस्माकं शिरस्थानानि पश्यतु, अथवा अस्माकं शिरस्त्राणानि पश्यतु, अस्माकं किरीटानि त्यक्तानि तानि पश्यतु इति कृत्वा एते वनं प्रति प्रस्थिताः इति कथा प्रथमाङ्के अस्मिन् नाटके कथिता। उत्तरत्र प्रायशः इदानीम् अस्य मासस्य अन्ते भविष्यति पुनः शनिवासरः, तदा एतत् अनुवर्तयिष्यामः।